हरिः ओम श्री गुरुभ्यो नमः. These shlokas are recorded by separating the stanza word by word for easy learning. Please share your feedback in the comment. Kindly subscribe and share to others. Om Namo Bhagavate Vasudevaya. Om Namo Narayanaaya. श्रीमन्नारायणीयं दशकं 37 श्लोका 6 श्रुत्वा कर्णरसायनं तव वचः सर्वेषु निर्वापित श्रुत्वा कर्णरसायनं तव वचः सर्वेषु निर्वापित स्वान्तेषु ईशगतेषु स्वान्तेष्वीशगतेषु तावककृपा पीयूषतृप्त आत्मसु स्वान्तेष्वीशगतेषु तावककृपा पीयूषतृप्तात्मसु श्रुत्वा कर्णरसायनं तव वचः सर्वेषु निर्वापित स्वान्तेष्वीशगतेषु तावककृपा पीयूषतृप्तात्मसु श्रुत्वा कर्णरसायनं तव वचः सर्वेषु निर्वापित स्वान्तेष्वीशगतेषु तावककृपा पीयूषतृप्तात्मसु विख्याते मधुरापुरे किल भवत् सान्निध्य पुण्य उक्तरे विख्याते मधुरापुरे किल भवत् सान्निध्य पुण्योक्तरे धन्यां देवकनन्दनाम् उद्वहत् राजासशूरात्मजः धन्यां देवकनन्दनाम् उद्वहत् राजासशूरात्मजः विख्याते मधुरापुरे किल भवत् सान्निध्य पुण्योक्तरे धन्यां देवकनन्दनामुद्वहत् राजासशूरात्मजः श्रुत्वा कर्णरसायनं तव वचः सर्वेषु निर्वापित स्वान्तेष्वीशगतेषु तावककृपा पीयूषतृप्तात्मसु विख्याते मधुरापुरे किल भवत् सान्निध्य पुण्योक्तरे धन्यां देवकनन्दनाम् उदवहत् राजासशूरात्मजः श्रुत्वा कर्णरसायनं तव वचः सर्वेषु निर्वापित स्वान्तेष्वीशगतेषु तावककृपा पीयूषतृप्तात्मसु विख्याते मधुरापुरे किल भवत् सान्निध्य पुण्योक्तरे धन्यां देवकनन्दनामुदवहत् राजासशूरात्मजः श्रुत्वा कर्णरसायनं तव वचः सर्वेषु निर्वापित स्वान्तेष्वीशगतेषु तावककृपा पीयूषतृप्तात्मसु विख्याते मधुरापुरे किल भवत् सान्निध्य पुण्योक्तरे धन्यां देवकनन्दनामुदवहत् राजासशूरात्मजः श्रुत्वा कर्णरसायनं तव वचः
सर्वेषु निर्वापित स्वान्तेष्वीशगतेषु तावककृपा पीयूषतृप्तात्मसु विख्याते मधुरापुरे किल भवत् सान्निध्यपुण्योक्तरे धन्यां देवकनन्दनामुदवहत् राजा सशूरात्मजः